संस्कृतं पञ्चमे कक्ष्या द्वितीयः पाठः अवधानेन कर्तव्यम्। एकत्र किञ्चन वनम् अस्ति। तत्र कश्चन सिंहः वसति। एकदा बुभुक्षितः सः भक्षणमन्विष्य अटति। सः एकां गुहां पश्यति। सिंहः गुहायाः अन्तः प्रविश्य चिन्तयति, अत्र निश्चयेन कोऽपि जन्तुः आगमिष्यति, अतः अत्र निलीय तिष्ठामि इति। तदा कश्चन जम्बूकः आगच्छति। गुहामुखे सिंहस्य पादचिह्नानि पश्यति। सः चिन्तयति, सिंहः गुहायाम् अस्ति इति। तद् परीक्षितुं सः जम्बूकः उच्चैः गुहां पृच्छति, भो गुहे, भो गुहे, आगतः अहं, त्वं कुतः न प्रतिवदसि? किमपि न वदसि चेत् गुहान्तरं गच्छामि इति। तदा सिंहः चिन्तयति, एषा गुहा प्रतिदिनं तस्मै प्रत्युत्तरं ददाति इति। सः उच्चैः गर्जति। सिंहगर्जनं श्रुत्वा जम्बूकः ततः धावति। अवधानेन कार्याणि कर्तव्यानि।